శివానందలహరి 28 సారూప్యం తవ పూజనే శివ మహాదేవేతి సంకీర్తనే సామీప్యం శివ భక్తి దూర్యజనతా సాంగత్య సంభాషణే సాలోక్యం చ చరాచరాత్మకతను ధ్యానే భవానీపతే సాయుధ్యం మమ సిద్ధమత్ర భవతి స్వామిన్ కృతార్థోస్మ్యహం 29 त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षाम्ये दिशचाक्षुषीं सकरुणां दिव्यै चिरं प्रार्थिताम् शम्भो लोकगुरो मदीय मनसः सौख्योपदेशं कुरु 30 वस्त्रोद्धूतविदौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो 31 नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुम् सर्वामत्यपलायनौषधमति ज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेव त्वया 32 ज्वालोग्रः सकलामरातिभयदः क्षेळं कथं वा त्वया दृष्टः किञ्च करे धृतः करतले किं पक्वजिह्वाफलं जिह्वायां निहितच्च सिद्धगुटिका वाकण्ठदेशे भृतः किन्ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद 33 नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमप्यालोकनं मादृशाम् स्वामिन्नस्थिरदेवतानुसरणा यासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत्किं प्रार्थनीयं तदा 34 किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यैः कथं लभ्यते भ्रस्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयम् पश्यन्निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् 35 योगक्षेमदुरन्दरस्य सकलः श्रेयः प्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहं 36 भक्तो भक्तिगुणावृते मुदुमृता पूर्णे प्रसन्ने मनः कुम्भे साम्ब तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् सत्वं मन्त्रमुदीरयन्निज शरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् 37 आम्नायां बुधिमादरेण सुमनः
सङ्गासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मदित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते 38 प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते 39 धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालासुखाविष्कृतः ज्ञानानन्दमहौषधिसुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते 40 धीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतै च सदाशिवस्य चरिताम्भोरासि दिव्यामृतैः हृत्केदारयुता च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कुतः 41 पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकर्णने जिह्वा चित्तशिरोङ्घ्रिहस्तनयना श्रोत्रैरहं प्रार्थितो मामाज्ञापय तन्निरूपय मुहुर्मामेव मामेव चः गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुणस्तोमच्चाप्तबलं गणेन्द्रियचयो द्वाराणि देहस्थितः विद्यावस्तु समृद्धिरीत्य किल सामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु 43 मा गच्छ स्वमितस्ततो गिरिशिखो मय्येव वासं कुरु स्वामिन् आदिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगमदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभञ्च सम्प्राप्स्यसि 44 करलग्नमृगः करीन्द्रभङ्गो घनसाद्धूलविखण्डनोस्तजन्तुः गिरिशो विसिदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः 45 छन्दःसाखिसिकान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापाधिनिकेतभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिसिकामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगळी नीडे विहारं कुरु 46 आकीर्णेन कराजिकान्तिविभवैरुद्यत्सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते
नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौदान्तरे 47 शम्भोद्यानवसन्तसङ्गिनि वृदारामे गज्जीर्णच्छदाः स्रस्ता भक्तिलता चटा विलसिताः पुण्यप्रवाळस्त्रिताः दीप्यन्ते गुणकोरकाः जपवच पुष्पा च सद्वासनाः ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः 48 नित्यानन्दरसालयं सुरमुनि स्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भोद्यानसरोवरं व्रजमनोहंसावतं स्थिरं किं क्षुद्राश्रयपल्वलभ्रमण संजातश्रमं प्राप्स्यसि 49 आनन्दामृतपूरिता हरपदाम्बोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटली आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता 50 सन्ध्यारम्भविजृम्भितं श्रुतिशिरः स्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं 51 भृङ्गीचानटनोत्कटकरिमद ग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षसुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमरादिपो विहरतां श्रीशैलवासी विभुः 52 कारुण्यामृतवर्षिणं घनविपत्कृष्मच्चिदाकर्मठं विद्यासस्यफलोदयाय सुमनः संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चच्चटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः 53 आकाशेन सिखी समस्तफणिनां नेत्राकलापीनतानुग्राही प्रणवोपदेशनिनदैः केकीति योगीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे 54 सन्ध्याघर्मदिनात्ययो हरिकरा ग्रहप्रभूतानकध्वानो वारिदगर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन् उज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे 51 आध्यायामि तेजसे श्रुतिपदे वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने
ध्येयायाखिलयोगिभिः सुरगणैः ध्येयाय मायाविने सम्यक् ताण्डवसम्भ्रमाय जटिने सेयं नतिस्सम्भवे 56 नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये माया सृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायं ताण्डवसम्भ्रमाय जटिने सेयं नतिस्सम्भवे 57 नित्यं सोदरपोषणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः त्वं सर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम् 58 एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटि सूर्यप्रभः वेद्यः किं न भवस्य भोगनतरं कीदृग्मवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव 59 हंसः पद्मवनं समीक्षति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं च होरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् 60 रोदस्थोयहृतश्रमेण पथिकच्छायान्तरोर्वृष्टितो भीतस्वस्थगृहं गृहस्थमतिथिर्दीनः प्रभुं धार्मिकं दीपं सन्तमसाकुलच्च शिखिनं सीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोपदाम्बोरुहम् 61 अंकोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वीनैज विभुं लताक्षितिरुहं सिन्धुसरिद्वल्लभं प्राप्नोति यथा तथा पशुपतेः पादारविन्दद्वयं चेतो वृत्तिरूपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते 62 आनन्दासुभिरातनोति पुलकं नैर्मल्यतच्छादनं वाचा शङ्खमुखस्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्वसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति 63 मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूषाम्बुनिषेचनं पुररिपोर्दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किं न करोत्यहो वनचरो भक्तावतंसायते 64 वक्षस्थाडनमन्तकस्य कठिनापस्मारसम्मर्दनं भूभृपर्यटनं नमः सुरशिर कोटीरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते
మచ్చేతో మణిపాదుకా విహరణం శంభో సదాంగీకురు. 65. వక్షస్థాడన శంకయా విచలితో వైవస్వతో నిర్జరా కోటిరోజ్వలరత్నదీపకలికా నీరాజనం కుర్వతే దృష్ట్వా ముక్తివధూస్తనోతి నిభృతా శ్లేషం భవానీపతే యచ్చేతస్తవ పాదపద్మభజనం తస్యేహ కిందుర్లభం. 66. క్రీడార్థం సృజసి ప్రపంచమఖిలం క్రీడామృగాస్తే జనాః యత్కర్మాచరితం మయా చ భవతః ప్రీత్యై భవత్యేవ తత్ శంభో స్వస్య కుతూహలస్య కరణం మచ్చేష్టితం నిశ్చితం తస్మాన్మామకరక్షణం పశుపతే కర్తవ్యమేవ త్వయా.